मः शिवाय कालभैरवाष्टगं देवराजसेव्यमानपावनाघ्रिपङ्गजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दिदं दिगम्बरम् कालभैरवं भजे भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्डमीप्सिद्धार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुराधिनाथकालभैरवं भजे शूलडङ्गपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं भ्रभुं विजित्रताण्डवप्रियम् काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवल्सलं स्थितं समस्तलोकविग्रहं विनिकोणन्मनोज्ञ काशिकापुराधिनाथ भजे धर्मसेतुपालगं त्वधर्ममार्गनाशकं कर्मपाशमोजगं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिदाङ्गमण्डलं काशिकापुराधिनाथ भजे रत्नपादुगाप्रभाभिरामपादयुग्मगं नित्यमद्वितीयमिष्टदैवदं निरञ्जनं मृत्युदर्पनाशनं कराळदं श्रमोक्षणं काशिका भजे अट्टहासभिन्नपद्मजाण्डकोशसन्दधिम् दृष्टिपादनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनादकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधगं विभुं निधिमार्गकोविदं पुरातनं जगत्पदिं काशिका भजे कालभैरवाष्टगं पढन्धिये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितं कालभैरवाष्टगं सम्पूर्णम् ॐ नमः शिवाय